श्रीनरसिंह ऋणमोचनस्तोत्रम्। श्रीगणेशाय नमः। ॐ देवानां कार्यसिद्ध्यर्थं सभास्तम्भस्तमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कोटिसूर्यप्रतीकाशम् अभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् इति श्रीनृसिंहपुराणे ऋणमोचनस्तोत्रं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।